नमो नमः। केन्द्रीय संस्कृत विश्वविद्यालयः तस्य एतत् अनौपचारिक संस्कृत शिक्षण केन्द्रम्। एतस्य संस्कृत भाषा दक्षता पाठ्यक्रम वर्गः। अत्र भवतां सर्वेषां हार्दं स्वागतम्। संस्कृत भाषा दक्षता पाठ्यक्रम वर्गे वयं द्वितीयस्तबके व्यवहारप्रदीपः पुस्तकस्य द्वितीय भागे चतुर्थस्तबके उपसर्गाणां पाठं पठामः। उपसर्गाणां विषये ह्यः गतवर्गे वयम् अभ्यासं कृतवन्तः। गतवर्गे वयं तत्र उपसर्गाणां विषये पठितवन्तः। उपसर्गाः 22 सन्ति। उपसर्गाः कति सन्ति? द्वाविंशतिः सन्ति। उपसर्गाः 22 सन्ति। एतेषाम् उपसर्गाणां प्रयोगः धातोः पश्चात् भवति अथवा पूर्वं भवति? पूर्वं भवति। एतेषाम् उपसर्गाणां प्रयोगः धातोः पूर्वं भवति। अस्तु, तर्हि लट् लकारे, लोट् लकारे, लृट् लकारे यदि उपसर्गस्य प्रयोगः अस्ति तर्हि क्रियापदस्य रूपे किमपि भेदः, कोऽपि भेदः भवति वा? आम्। रूपे भेदः लट् लोट् लृट् लकारे प्रायः न भवति। प्रणमति अस्ति तर्हि प्रणमति, प्रणमतु इति कुत्रचित् भवति। प्रायः भेदः नास्ति। किन्तु लङ् लकारे किं भवति? क्रियापदम् अस्ति, क्रियापदात् पूर्वम् अकारस्य आगमनं भवति। अकारस्य आगमनं भवति। अतः गच्छति अगच्छत्, पठति अपठत् एवं यदा आगमनं भवति तदा उपसर्गतः पूर्वम् अकारः आगच्छति अथवा क्रियापदात् पूर्वम् आगच्छति? कुत्र आगच्छति? लङ् लकारे अकारः पूर्वम् आगच्छति। लङ् लकारे अकारः क्रियापदात् पूर्वम् आगच्छति अथवा उपसर्गात् पूर्वम् आगच्छति? कस्मात् पूर्वम् अकारः आगच्छति? क्रियापदात् पूर्वम् आगच्छति। तर्हि उपसर्गः अस्ति, क्रियापदम् अस्ति, तर्हि उपसर्ग क्रियापदयोः मध्ये आगच्छति, क्रियापदात् पूर्वं, न तु उपसर्गात् पूर्वम् इति अवधानं कुर्वन्तु। तदनन्तरम् आवश्यकं सन्धिप्रकारं कुर्वन्तु। अस्तु, तर्हि सन्धि इति नियमम् अहं बहु न पाठयामि, किन्तु अत्र उपसर्गदृष्ट्या अस्माकं पाठ्यपुस्तके यथा बोधितमस्ति तथा वयम् अभ्यासं कृतवन्तः। प्रति, परि इति उपसर्गः अस्ति, नि, अनन्तरम् अ आगच्छति, न्य, पर्य, परि अ, पर्य, परि उ, पर्यु। तर्हि यः इ अस्ति तस्मात् अनन्तरं स्वरः अस्ति, इ स्थाने य इति भवति। अनु अस्ति तर्हि उ, अनु, उ स्थाने व भवति। एवं कानिचन परिवर्तनानि वयं दृष्टवन्तः। प्र, परा, अ अथवा आ अस्ति, उत, उप, अत्र किं भवति? अ तथा अ मिलित्वा आ भवति। प्राकाशत, प्राणमत्, प्राविशत्, उपाविशत्। एवम् अग्रे अन्ये उपसर्गाः यदि सन्ति तर्हि सम् अस्ति, उत् अस्ति, तर्हि तदनुसारम् अर्ध अक्षरे अकारस्य प्रवेशः भवति। त अस्ति तर्हि तस्य स्थाने उत्, द इति भवति। तर्हि एतान् नियमान् वयम् अभ्यासमाध्यमेन अत्र दृष्टवन्तः। अद्य वयं किञ्चित् अग्रे चलामः। एतेषाम् उपसर्गाणां प्रयोगयुक्तः पाठः अस्ति, पाठं वयं पठामः। फलकं भवन्तः द्रष्टुं शक्नुवन्ति वा? एकदा सूचयन्तु माम्, अहम् इतः प्रदर्शयामि। अस्तु, तावत्पर्यन्तं प्रकाशते एतस्य लङ्लकारस्य रूपाणि कः श्रावयति? यावत्पर्यन्तम् अहं फलकं दर्शयामि तावत् प्रकाशते एतस्य लङ्लकारम् नास्ति कोऽपि?
अहं वदामि महोदय। श्वेता महोदय स्वागतम्। प्राकाशत, प्राकाशेतां, प्राकाशन्त, प्राकाशथाः, प्राकाशेथां, प्राकाशध्वं, प्राकाशे, प्राकाशावहि, प्राकाशामहि। समीचीनम्। प्राकाशे प्राकाशावहि प्राकाशामहि। अस्तु, एवमेव अन्यम् एकम् उपसर्गं स्वीकृत्य अनु उपसर्गं परि नि इति उपसर्गं स्वीकृत्य एकं क्रियापदं वक्तुं शक्नुमः वा? लङ् लकारे भूतकाले फलकम् आगच्छति वा तत्र? न। इतः दर्शयति। अहं वदामि। आं वदतु। अन्वगच्छत्। अन्वगच्छत्। हाँ, पूर्णानि रूपाणि वदति वा? अन्वगच्छत् समीचीनम्। अन्वगच्छत्, अन्वगच्छेताम्, अन्वगच्छन्त, अन्वगच्छथाः, अन्वगच्छेथाम्, अन्वगच्छध्वम्, अन्वगच्छे, अन्वगच्छावहि, अन्वगच्छामहि। समीचीनम्, उत्तमः प्रयत्नः। अनुगच्छति इति परस्मैपदी क्रियापदम् अस्ति, आत्मनेपदे नास्ति। तर्हि अन्वगच्छत् इति प्रयोगः अन्वगच्छत इति नास्ति, लङ्लकारस्य प्रयोगः नास्ति। पुनः वदति वा परस्मैपदे एकवारम्? अन्वगच्छत् परस्मैपदे अस्ति। अस्तु, अन्यः कः वदति? निवेदयति एतस्य लङ्लकारं कः वदति? अहं वदामि। आं स्वागतम्। अन्वगच्छत्, ताम्, अन्वगच्छन्, अन्वगच्छः, अन्वगच्छतम्, अन्वगच्छत, अन्वगच्छम्, अन्वगच्छाम। समीचीनं, सुन्दरम्। अन्वगच्छम्, अन्वगच्छाव, अन्वगच्छाम। महोदय, आं स्वागतम्। सम्यक् अस्ति वा? आम्। परिपालयति, परिपालयति एतस्य लङ्लकारं कः वदति? अहं वदामि महोदय। स्वागतम्। पर्यपालयत्, पर्यपालयेतां, पर्यपालयन्त, पर्यपालयथाः, पर्यपालयेथां, पर्यपालयध्वम्, पर्यपालये, पर्यपालयावहि, पर्यपालयामहि। हाँ, एतानि क्रियापदानि परस्मैपदीनि सन्ति वस्तुतः। पश्यतु, स्क्रीन् अस्ति भवतां सम्मुखे, परिपालयति अस्ति, परिपालयते अस्ति, तर्हि
आत्मनेपदमपि शक्यते, किन्तु ण्यन्तम् अस्ति, अतः आत्मनेपदे अपि रूपम् अङ्गीकर्तुं शक्नुमः। पर्यपालयत, पर्यपालयेतां, पर्यपालयन्त, पर्यपालयथाः, पर्यपालयेथां, पर्यपालयध्वं, पर्यपालये, पर्यपालयावहि, पर्यपालयामहि। समीचीनम्। अस्तु, अत्र यद् उत्तरं लेखनीयमस्ति तत्र पर्यपालयत् इति लेखनीयमस्ति 4 चरणेषु। पुस्तके यत् अहं पृष्ठं दर्शयामि तत्र। एतानि परस्मैपदीनि एव क्रियापदानि सन्ति। उपसर्गविषये प्रश्नः परस्मैपदं स्वीकृत्य अपि भवति, आत्मनेपदं स्वीकृत्य अपि। एतत् स्मरन्तु भवन्तः। उपसर्गविषये यदा प्रश्नः भविष्यति प्रश्नपत्रे, तर्हि केवलम् आत्मनेपदे एव नास्ति, अतः उत्तरं जागरूकतया लिखन्तु। अन्वगच्छत् अथवा अनुगच्छति इति प्रश्नः अस्ति, तर्हि अनुगच्छति परस्मैपदं दृष्ट्वा परस्मैपदे एव उत्तरं लिखन्तु। स्मरिष्यन्ति एतत्? आम् न? आम्। आम् महोदय। हाँ, अधुना वयम् आत्मनेपदीनि क्रियापदानि लिखामः, अतः मनसि आत्मनेपदम् एव भवति। उपसर्गविषये जागरूकता आवश्यकी। पश्यन्तु, क्रियापदं परस्मैपदी अस्ति अथवा आत्मनेपदी। आत्मनेपदी क्रियापदं पठामः, आत्मनेपदी क्रियापदं पठामः, तर्हि परस्मैपदं विस्मरणीयं नास्ति। तस्य अपि यथाकालम् उपयोगः भवति, तस्य अपि परीक्षणं भवति। अत्र उपसर्गविषये बहवः प्रश्नाः परस्मैपदिनः धातून् स्वीकृत्य भवन्ति। अतः लेखनसमये जागरूकतया। अत्र पश्यन्तु, भवतां सम्मुखे यत् पृष्ठम् अहम् उद्घाटितवान् अस्मि तत्र 10 प्रश्नाः सन्ति। 10 अपि परस्मैपदिनः प्रश्नाः सन्ति। इतः एकः द्वौ वा प्रश्नः आगन्तुं शक्नुवन्ति। तर्हि परस्मैपद अस्ति तर्हि परस्मैपदानुसारम्, आत्मनेपदमस्ति तर्हि आत्मनेपदानुसारम्। एतां प्रक्रियां सम्यक् अवगच्छन्तु। भूतकाले क्रियापदस्य आदौ अकारः योज्यते खलु, सः धातोः पूर्वम् उपसर्गात् अनन्तरं च योजनीयः। एतम् अंशं सम्यक् स्मरन्तु। अकारः भवति सः क्रियापदात् पूर्वं भवति, उपसर्गात् पूर्वं न भवति। अतः एतत् विस्मरणं मास्तु सर्वथा। अत्र पश्यन्तु, अप्रतिवदत् न, प्रत्यवदत्। अस्तु, अग्रे एतेषाम् उपसर्गाणां प्रयोगं कृत्वा लङ्लकारस्य रूपाणि। अत्र सर्वाणि अपि क्रियापदानि परस्मैपदीनि क्रियापदानि सन्ति। उपसर्गेषु आत्मनेपदीनां क्रियापदानां प्रयोगः न्यूनः कृतः अस्ति, किन्तु सर्वथा नास्ति इति न। अधिकानि क्रियापदानि परस्मैपदस्य सन्ति। गतवर्षे पठितवन्तः, तस्य एव पुनः स्मारणम् अस्ति। अस्तु, त्वा ल्यप् अत्रापि उपसर्गाणां भूमिका भवति। अत्र पश्यन्तु, एतानि आत्मनेपदस्य क्रियापदानि। यथा पिता ग्रामात् निवर्तते, किं भविष्यति? निवर्तते, न्यवर्तत, पिता। वर्तत, हाँ, न्यवर्तत, न्यवर्तत। हाँ, अस्तु, न्यवर्तत एतस्य रूपाणि परस्मैपदे लेखिष्यन्ति, आत्मनेपदे वा? न्यवर्तत आत्मनेपदी। अत्र आत्मनेपदे, किन्तु अगच्छत्, अपठत्, एवमेव अन्वगच्छत्, अन्वहसत्, व्यहसत्, एतानि रूपाणि परस्मैपदे। समीचीनम्। दुष्टः नियमम् उल्लङ्घते, दुष्टः नियमम् उल्लङ्घते।
एतस्य लङ् लकारे किं भविष्यति? दुष्टः नियमम् उल्लङ्घते। दुष्टः नियमम् उल्लङ्घते, न जानाति कोऽपि? दुष्टः नियमम् उल्लङ्घत उदलङ्घत दुष्टः नियमम् उदलङ्घत्। उदलङ्घत, उदलङ्घत् न, उदलङ्घत। अस्तु, उपसर्गाणां पाठं वयं पठामः कर्णस्य उदारता। एका कथा अस्ति कर्णस्य उदारता। एनं पठामः अथवा पूर्वपाठमेव पठामः? एकक्षणम्। उदलङ्घत एतस्य रूपाणि तावत्पर्यन्तं कः वदति? अक्षय महोदय वदति वा? आं महोदय, प्रयत्नं करोमि। स्वागतम्। उदलङ्घत, उदलङ्घेताम्, उदलङ्घन्त, उदलङ्घथाः, उदलङ्घेथाम्, उदलङ्घध्वम्, उद उदलङ्घे उदलङ्घे, उदलङ्घावहि, उदलङ्घामहि। समीचीनम्। उदलङ्घे, उदलङ्घावहि, उदलङ्घामहि। अस्तु, एतं पाठं पठितुम् इच्छन्ति गुरुभक्तः उपमन्युः अथवा सः एव उपसर्गाणाम्? अक्षय महोदय? आं महोदय। कं पाठम् इच्छन्ति स्म? उपसर्गाणां पाठः अस्ति, तं पाठम् भवान्, अथवा अत्र कथा अस्ति खलु, अतः कर्तुं शक्नुवन्ति कथां स्वयं? तर्हि कथायां द्वित्रः अपरिचिताः शब्दाः सन्ति। अहं केवलं तेषां शब्दानां बोधं कारयामि। पीनः, दृढः, पीनः च असि। पीनः इत्युक्ते स्वस्थः, स्थूलः, पीनः। एतस्य पर्यायवाची शब्दः आगतः अस्ति पीवान। पुनरपि पीवानं दृष्ट्वा, पीवन इति प्रातिपदिकमस्ति, पीवन। पीनः तस्य पर्यायवाची अस्ति पीवन। पीवन इति प्रातिपदिकमस्ति। एतस्य रूपाणि कथं भविष्यति? पीवा, पीवा, पीवानौ, पीवानः। पीवा, पीवानौ, पीवानः। आत्मन समानम। हाँ, राजन की तरह चलेगा ना सर? हाँ, राजन के समान। ओके। पीवा, पीवानौ, पीवानः, पीवानं, पीवानौ, पीनः। अग्रे गत्वा पीनः इति भविष्यति।
पीवानं दृष्ट्वा। पीवान इत्युक्ते स्थूलः। अस्तु, अग्रे तं पुनरपि पीनम् अवलोक्य। अत्रापि पीनः इति अस्ति। सम्यक् अस्ति। तर्हि उपसर्गाणामेव पाठं स्वीकरोमि। कर्णस्य उदारता। अत्र पाठे उपसर्गाणां प्रयोगः अस्ति। कर्णः, एतस्य विषये वयं जानीमः खलु सर्वे। कर्णः कः अस्ति, कः आसीत्, आम् आचार्य। जानीमः। दानशूरः आसीत्। दानशूरः कुन्त्याः प्रथमः पुत्रः। महाभारतयुद्धसमये कर्णः अभवत्। महाभारतस्य कथां वयं सर्वे पठितवन्तः, ज्ञातवन्तः। महाभारतम् इति एकम् ऐतिहासिकं काव्यमस्ति। तत्र इतिहासस्य वर्णनम् अस्ति। महाभारते अनेके वीराः अभवन्, अनेके विद्वांसः अभवन्। ते विद्वांसः महाभारतस्य युद्धसमये कौरवपाण्डवानां युद्धम् अनिवार्यम् अभवत्। तदा विभागद्वये विभक्ताः अभवन्। तर्हि तस्य समयस्य युद्धस्य कारणेन महाभारतं वयं जानीमः। किन्तु महाभारतं केवलं युद्धस्य एव कथा नास्ति। महाभारतं सम्पूर्णं शास्त्रम् अस्ति। महाभारतं पञ्चमः वेदः इति नाम्ना अपि प्रसिद्धम् अस्ति। तत्र महाभारतविषये एका उक्तिः अस्ति, यत् इह महाभारते अस्ति तद् एव सर्वत्र अथवा अन्यत्र अस्ति। यद् इह अस्ति तद् अन्यत्र, यत् इह नास्ति न तद् अन्यत्र क्वचित्, न तत् क्वचित्, तद् अन्यत्र कुत्रापि नास्ति। अर्थात् महाभारते जीवने आवश्यकं सर्वमपि तत्त्वं वर्णितम् अस्ति, व्याख्यातम् अस्ति। तर्हि महाभारतं केवलं युद्धशास्त्रमेव नास्ति। युद्धं तु एका घटना अस्ति, पार्ट ऑफ हिस्ट्री। किन्तु तद् अतिरिक्तमपि जीवनस्य सर्वविधं तत्त्वं तत्र अस्ति। तत्रैव एकं पात्रमस्ति कर्णः। कर्णः सूतपुत्रः इति नाम्ना अपि प्रसिद्धः अस्ति। सः कुन्त्याः पुत्रः आसीत्, किन्तु कुन्ती तं त्यक्तवती इति कथा प्रसिद्धा अस्ति। वयं महाभारतकथायाम् एतत् सर्वं पठितवन्तः, श्रुतवन्तः, ज्ञातवन्तः। तस्यैव कर्णस्य विषये अद्यपर्यन्तं वयं सर्वे तं जानीमः, दानवीरः कर्णः, दानशूरः कर्णः इति नाम्ना। सः दानेषु अन्यतमः आसीत्। दाने सः सर्वान् तत्कालिकान् जनान् सः अतिशेते, तेभ्यः अत्यधिकं दानवीरः आसीत्। अतः तस्यैव दानवीरस्य कर्णस्य कथा अत्र अस्ति। अत्रापि सः कीदृशः दानी आसीत् एकया घटनया वयं जानीमः। तर्हि पाठः अस्ति कर्णस्य उदारता। कर्णस्य इति का विभक्तिः, किं प्रातिपदिकं, किमन्तः शब्दः? कर्णस्य पुल्लिंग शब्दः, अकारान्त पुल्लिंग शब्दः। कर्ण पुल्लिंग शब्द महोदय और षष्ठी विभक्ति एक वचन। षष्ठी विभक्ति एकवचन। अकारान्त पुल्लिंग, षष्ठी विभक्ति अकारान्त पुल्लिंग शब्द। समीचीनम्। अस्तु, एतं पाठं कः पठति भवत्सु? अहं पठामि महोदय। प्राप्तिः पठतु। स्वागतम्। प्राप्तिः पठतु। अग्रे पुष्पा महोदय। पाठ्यबिन्दुः उपसर्गप्रयोगाः। पाठस्य नाम कर्णस्य उदारता। महाभारतं
भारतीयसंस्कृतेः अमूल्यं ग्रन्थरत्नम् अस्ति। तत्र कर्णस्य विषये एका कथा प्रसिद्धा अस्ति। एकदा भगवान् श्रीकृष्णः पाण्डवान् प्रत्यागच्छत्। कथोपकथने श्रीकृष्णः कर्णस्य उदारतां प्राशंसत्। कर्णस्य प्रशंसा अर्जुनाय न अरोचत। अतः अर्जुनः कृष्णं प्रत्यभाषत, हे सखे, अस्मिन् महीतले मम भ्रातुः धर्मराजस्य युधिष्ठिरस्य समः नास्ति कोऽपि उदारः। तथापि भवान् भ्रातुः समक्षं कर्णं बहु प्रशंसति। भगवान् प्रत्यवदत्, अद्य अवसरः नास्ति, कदाचित् अन्यस्मिन् दिने त्वाम् एतत् प्रतिबोधयिष्यामि। ततः एकदा कृष्णः अर्जुनं समाहूतवान्। तौ उभौ अपि ब्राह्मणवेषं परिधाय युधिष्ठिरस्य राजभवनं सम्प्राप्तवन्तौ। महाराजः युधिष्ठिरः तयोः ब्राह्मणयोः सेवां विधाय आगमनस्य कारणम् अपृच्छत्। ब्राह्मणः कृष्णः धर्मराजं प्रत्यभाषत्, हे राजन्, शुष्कचन्दनदारूणाम् अंशभारं कामये इति। तदा वर्षकालः प्रावर्तत। पर्याप्तम्। अंशभारं कामये इति। अग्रे पठतु पुष्पमहोदय। तदा वर्षकालः प्रावर्तत। अतः कुतश्चित् केनचित् प्रकारेण वा दारु आनीयते चेत् आर्द्रं भविष्यति। तथापि युधिष्ठिरः सेवकान् नगरं प्रेषितवान्। ते सेवकाः सर्वत्र परिभ्रम्य न कुत्रापि शुष्कं चन्दनकाष्ठं प्राप्तवन्तः। ततः धर्मराजः न्यवेदयत्, इदानीं शुष्कं चन्दनकाष्ठं कुत्रापि नैव मिलति। अन्यत् किमपि इच्छतः चेत् वदतां सहसा दास्यामि इति। कृष्णः प्रत्यवदत्, मास्तु, शुष्कं चन्दनकाष्ठं नास्ति चेत् अन्यत् किमपि न अभिलषामि। ततः अर्जुनेन सह भगवान् श्रीकृष्णः तेनैव ब्राह्मणवेषेण कर्णस्य द्वारं प्राप्तवान्। अग्रे कः पठति? अहं पठामि महोदय। शिल्पा महोदय। कर्णः श्रद्धया तौ समसेवत। सः तौ आसन्दयोः उपावेश्य आगमनस्य अभिप्रायं पर्यपृच्छत्। कृष्णः तदेव वाक्यं शुष्कचन्दनदारूणाम् अंशभारं कामये इति आवर्तयत्। तत् श्रुत्वा कर्णः सहसा धनुः समुत्थापितवान्। त्वरितमेव बाणैः द्वाराणि, आसन्दान्, कपाटान्, पर्यङ्कान्, बहूनि चन्दनदारुनिर्मितानि वस्तूनि विखण्डितवान्। एवं तयोः पुरतः चन्दनकाष्ठानां राशिं कृतवान्। तद् विलोक्य कृष्णः कर्णम् अपृच्छत्, भो राजन्, भवान् किमर्थम् एतानि बहुमूल्यानि द्रव्याणि विनाशयति? कर्णः प्रत्यवदत्, हे विप्रवर, सम्प्रति वर्षाकालः प्रचलति। कुत्रापि शुष्कं काष्ठं न समुपलभ्यते। यत्र कुत्रापि मिलिष्यति चेत् तदानयने पुनः आर्द्रं भविष्यति। भवान् केवलं शुष्कं काष्ठम् अभिलषति। अतः उपायान्तराभावात् एतानि वस्तूनि विखण्डितवान्। किञ्च एतानि द्रव्याणि कालान्तरे पुनः निर्मितानि भविष्यन्ति।
एतेषां विनाशेन मयि खेदः नास्ति, परन्तु इतः अतिथिः रिक्तहस्तः निवर्तिष्यते चेत् एतस्य कष्टं मम हृदं भृशं परिपीडयिष्यति। एवम् उक्त्वा कर्णः सेवकान् आहूय ब्राह्मणेन सह काष्ठभारं प्रेषितवान्। ब्राह्मणरूपः भगवान् अपि यशस्वी भव इति कर्णाय आशिषं प्रदाय अर्जुनेन सह निरगच्छत्। पर्याप्तम्। अहं वदामि हाँ, आचार्य। स्वागतं। गीता महोदय, स्वागतम्। प्रत्यागमनान्तरं कृष्णः अर्जुनं प्रबोधितवान्। सखे अर्जुन, धर्मराजस्य युधिष्ठिरस्य भवने अपि द्वाराणि आसन्दाः, अन्यानि च द्रव्याणि चन्दनदारुभिः निर्मितानि सन्ति, परन्तु तानि वस्तूनि प्रदातुं युधिष्ठिरस्य स्मरणं न अभवत्। किञ्च शुष्कचन्दनकाष्ठस्य याचने प्रत्युत्पन्नमतिः उदारमनाश्च कर्णः तानि सर्वाणि महार्घवस्तूनि विनाश्य महार्घवस्तूनि विनाश्य आवाभ्यां समर्पितवान्। वस्तुतः युधिष्ठिरः तु विचार्य धर्मे प्रवर्तते, किन्तु कर्णः स्वभावतः उदारः, अतः कर्णस्य उदारता महितले महीयते। सुभाषितम्। त्याग एको गुणः श्लाघ्यः किमन्यैर्गुणराशिभिः। सुन्दरं, बहु उत्तमम्। अत्र उपसर्गयुक्तानि पदानि आगतानि सन्ति। भवन्तः जानन्ति वा किं किं पदमस्ति तत्? प्रत्यागच्छत्। स्क्रीन् द्रष्टुं न शक्नुवन्ति वा भवन्तः? न। नेट्वर्क् गतं मध्ये। प्रसिद्धा प्रसिद्धा प्रशंसा प्रशंसा प्रत्यभाषत प्रत्यभाषत अथवा प्रत्यभाषत? प्रत्यभाषत प्रत्यभाषत, समीचीनम्। इतोपि किं किं? प्रत्यवदत्। प्रत्यवदत् बोधयिष्यामि इतोपि परिधाय। अस्तु, सम्यक्। विधाय। अस्तु, पर्याप्तम्। म्यूट् कुर्वन्तु, पृष्ठतः ध्वनिः अस्ति मैक्। कर्णस्य उदारता। कर्णस्य विषये वयं जानीमः, महाभारते पठितवन्तः एव। सः दानवीरः आसीत्। अस्तु, महाभारतं भारतीयसंस्कृतेः अमूल्यं ग्रन्थरत्नम् अस्ति। महाभारतं कस्याः अमूल्यं ग्रन्थरत्नम् अस्ति? महाभारतं भारतीयसंस्कृतेः अमूल्यं ग्रन्थरत्नमस्ति। महाभारतं भारतीयसंस्कृतेः कीदृशं ग्रन्थरत्नमस्ति? महाभारतं भारतीयसंस्कृतेः अमूल्यं ग्रन्थरत्नम् अस्ति। किं भारतीयसंस्कृतेः अमूल्यं ग्रन्थरत्नम् अस्ति? महाभारतं भारतीयसंस्कृतेः अमूल्यं ग्रन्थरत्नम् अस्ति। तत्र कर्णस्य विषये एका कथा प्रसिद्धा अस्ति। तत्र कर्णस्य विषये एका कथा का अस्ति? तत्र कर्णस्य विषये
एका कथा प्रसिद्धा अस्ति। एका कथा प्रसिद्धा अस्ति। प्रसिद्धा वस्तुतः उपसर्गः क्रियाया योगे भवति, क्रियायाः यत्र क्रियया सह योगः भवति, किन्तु प्रसिद्धः अत्र शब्दे अपि प्र इति उपसर्गस्य प्रयोगः अस्ति। यं वयम् उपसर्ग नाम्ना जानीमः प्र परा अप, प्रसिद्धा सिद्धा प्रसिद्धा। अस्तु, एकदा भगवान् श्रीकृष्णः पाण्डवान् प्रत्यागच्छत्। पाण्डवान् प्रत्यागच्छत्, अत्र उपसर्गस्य प्रयोगः अस्ति वा? आम् अस्ति। कः उपसर्गः अस्ति? प्रति प्रति अधिकं प्रत्यागच्छत्। पाण्डवान् प्रति आगच्छत्। कान् प्रति आगच्छत्? पाण्डवान् प्रति आगच्छत्। पाण्डवान् प्रति, अत्र प्रतियोगे का विभक्तिः भवति, जानन्ति, स्मरन्ति वा? द्वितीया। अतः पाण्डवान् प्रति आगच्छत्। अतः द्वितीया विभक्ति। अतः पाण्डवान् प्रति आगच्छत्। प्रति और आ इति उपसर्ग द्वयम् अस्ति। कथोपकथने श्रीकृष्णः, वस्तुतः प्रति इति भिन्नम् अव्ययम् अस्ति, अत्र आगच्छत् इति क्रियापदमस्ति। प्रति आगच्छत्, किन्तु प्रत्यागच्छत् इति दर्शितमस्ति। प्रति उपसर्गस्य प्रयोगमपि अत्रैव गणयित्वा। कथोपकथने, कथोपकथने चर्चा चलति प्रसंगे, प्रसंगवशात् श्रीकृष्णः कर्णं प्राशंसत्। कर्णस्य उदारतां प्राशंसत्। प्राशंसत् एतस्य लट् लकारे किं रूपम्? प्रशंसति। प्रशंसति। प्रशंसति परस्मैपदी अस्ति। प्रशंसति, प्रशंसतः, प्रशंसन्ति। और भूतकाले प्राशंसत्, प्राशंसतां, प्राशंसत्। सः कर्णस्य प्रशंसां कृतवान्। भगवान् श्रीकृष्णः वार्तायां चर्चायां परस्परं यदा वार्तालापः संवादः चलति, सः कर्णस्य प्रशंसां कृतवान्, किन्तु कर्णस्य प्रशंसां श्रुत्वा अर्जुनः म्लानमुखः भवति, दुःखितः भवति। कर्णस्य प्रशंसा अर्जुनाय नारोचत, न अरोचत। प्रशंसा, अत्र उपसर्ग अस्ति वा? प्रशंसा उपसर्ग अस्तु। अतः रोचते एतस्य योगे द्वितीया विभक्तिः भवति, सत्यं खलु? चतुर्थी अर्जुनाय न अरोचत। अतः अर्जुनः श्रीकृष्णं प्रति अभाषत, कृष्णं प्रत्यभाषत। अप्रतिभाषत अथवा प्रत्यभाषत किं रूपम्? प्रत्यभाषत। प्रति अभाषत। अप्रतिभाषत न, श्रीकृष्णं प्रत्यभाषत। हे सखे, श्रीकृष्णः अर्जुनस्य सखा। हे सखे, अस्मिन् महितले, अस्मिन् महितले, अस्मिन् इत्युक्ते किम्? अयम् अयं पुल्लिंग, इदं शब्दस्य पुल्लिङ्गरूपे सप्तमी विभक्ति। इदं महितलं नपुंसकलिङ्गे अस्ति। इदं महितलम्, अस्मिन् महितले, एतस्मिन् भूतले। मम भ्रातुः धर्मराजस्य युधिष्ठिरस्य समः नास्ति कोऽपि उदारः। मम भ्राता युधिष्ठिरः महान् उदारः अस्ति, बहु उदारः अस्ति। मम भ्रात्रा तुल्यः, मम भ्रात्रा सदृशः उदारः एतस्मिन् धरातले, भूतले कोऽपि नास्ति। कर्णस्य उदारता तु नास्ति एव, अन्यः कोऽपि नास्ति। तर्हि भवान् किमर्थं कर्णं प्रशंसति? तथापि भवान् भ्रातुः समक्षं कर्णं बहु प्रशंसति। भगवान् प्रत्यवदत्, एषः समयः अनुकूलः नास्ति, व्याख्यानस्य कृते उचितः नास्ति, अनन्तरं कदाचित् बोधयामि एतस्य विषये।
अद्य अवसरः नास्ति, कदाचित् अन्यस्मिन् दिने त्वां प्रतिबोधयिष्यामि। प्रतिबोधयिष्यामि अत्र वर्तमानकाले किं भवति? प्रतिबोधयति। प्रतिबोधयामि। प्रतिबोधयामि। प्रतिबोधयामि लङ्लकार अस्ति, प्रतिबोधयामि उत्तमपुरुषे। अस्तु, लुट् लकारे अस्ति, लट् लकारे प्रतिबोधयामि। लङ्लकारे किं भविष्यति? प्रतिबोधयिष्यति। बोधयत। प्रत्यबोधयत। यदि परस्मैपदी अस्ति तदा प्रत्यबोधयत। प्रति उपसर्गं भिन्नं कुर्वन्तु। बोधयति एतस्य लङ्लकारः अबोधयत्, प्रति अबोधयत्। प्रात्य प्र उपसर्गः नास्ति, प्रति उपसर्गः अस्ति। प्रत्यबोधयत् किं भवति? प्रत्यबोधयत्। श्रीकृष्णः तस्मिन् दिने न प्रत्यबोधयत्, सः उक्तवान् अन्यस्मिन् दिने प्रतिबोधयिष्यामि इति। अत्र पर्यन्तं परिच्छेदस्य अर्थः स्पष्टः? भगवान् किम् अवदत्? महोदय, प्रश्नः अस्ति। पृच्छतु। अत्र समः इति अव्ययम् अस्ति वा? तस्य कृते षष्ठी विभक्ति भवति। न, समः इति नास्ति अव्ययं। समः इति शब्दः अस्ति विशेषणरूपे। समः नास्ति, समा नास्ति, समं नास्ति, नास्ति मातृ समं स्वर्गं। समः इति विशेषणरूपे समानः इति अस्ति। महोदय प्रत्यबोधयत् होगा, प्रत्यबोधयत्, सत्यं। भगवान् प्रत्यवदत्। भगवान् किं प्रत्यवदत्? अद्य अवसरः नास्ति, कदाचित् अन्यस्मिन् दिने भगवान् प्रत्यवदत् अद्य अवसरः नास्ति, कदाचित् अन्यस्मिन् दिने त्वाम् एतत् प्रतिबोधयिष्यामि। प्रतिबोधयिष्यामि प्रति उपसर्ग अस्ति। अन्यस्मिन् इति का विभक्तिः? किं प्रातिपदिकम्? सप्तमी एकवचनं। अकारान्त इदं शब्दस्य नपुंसकलिङ्गे सप्तमी एकवचनम्। अस्मिन् नैव, अन्यस्मिन्। अन्यं शब्द पुल्लिङ्गे सप्तमी एकवचनम्। अन्यस्मिन् अन्यत् शब्द अस्ति। अन्यः नास्ति, अन्यः नास्ति, अन्यः नास्ति, अन्यत्। अन्यत् पुल्लिङ्गे अस्ति। यथा नपुंसकलिङ्गे अस्ति आचार्य। नपुंसकलिङ्गे यत् तत् इति वयं यथा पठामः तर्हि दकारान्त शब्द अस्ति यद्, तथैव दकारान्त शब्द अस्ति अन्यद्। किमन्तः शब्द अस्ति? दकारान्त, अन्यद्। दिनस्य कृते पुल्लिङ्गे भवति न महोदय? दिवसः पुल्लिङ्गे, दिनं दिने दिनानि नपुंसकलिङ्गे। आमां, तस्य क्षम्यतां महोदय। चिन्ता मास्तु। अन्यत् दिनं, यत् शब्दस्य रूपाणि तत् शब्दस्य रूपाणि समाने। तत् शब्दस्य तत् ते तानि। तर्हि यत् शब्दस्य रूपाणि कथं भवन्ति? यत् ये यानि। यत् ये यानि। तर्हि अन्यत् शब्दस्य रूपाणि? अन्यत् अन्ये अन्यम् अन्यानि। तत् शब्दस्य तत् ते तानि। तर्हि यत् शब्द यत् ये यानि। अन्यत् शब्दस्य अन्यानि। अन्यत् अन्ये अन्यानि। एतत् शब्दस्य एतत् एते एतानि। एतत् एते एतानि। तो अन्यम् अन्ये अन्यानि नास्ति।
अन्यत् अन्ये अन्यानि एवं रूपाणि सन्ति। अस्तु, तदा श्रीकृष्णः ततः एकदा तत् समये तस्मिन् समये वार्ता अभवत्। कर्णः अन्यत्र अस्ति, श्रीकृष्णः अन्यत्र, अर्जुनः अन्यत्र, सर्वे सामान्यतया व्यवहरन्ति। ततः अनन्तरं कदाचित् अकस्मात् एकदा श्रीकृष्ण यदा अर्जुनः सर्वं विस्मृतवान् प्रसङ्गे, तदा श्रीकृष्णः एकस्मिन् दिने अर्जुनम् आह्वयति। श्रीकृष्णः अर्जुनं समाहूतवान्। अत्र एतस्य वर्तमानकाले किं रूपम्? समाहूतवान्, समाह्वयति आचार्य। समाह्वयति। अत्र उपसर्गः अस्ति वा? आम्, सम उपसर्गः। सम प्लस अं अधिकम् आह्वयति। सम अधिकम आ, समाह्वयति। सम अधिकम आ और वेय धातु अस्ति वे, रूपं भवति ह्वयति, समाह्वयति। समाह्वयति एतस्य लङ् लकारे किं भविष्यति? समाह्वयति एतस्य लङ् लकारे समाह्वयत्। समाह्वयत् किं भवति? समाह्वयत्, सम अधिकम् आ अधिकम् अभयत्, समाह्वयत्। समाह्वयत्। समाह्वयत् किं भवति? समाह्वयत्। ततः एकदा श्रीकृष्णः अर्जुनं समाह्वयत्, भो अर्जुन आगच्छतु, अहं त्वां कुत्रचित् स्वीकरोमि, नयामि। तौ उभौ अपि ब्राह्मणवेषं परिधाय, तौ उभौ अपि श्रीकृष्णः अर्जुनः तौ उभौ अपि ब्राह्मणवेषं परिधाय, परिधाय किं क्रियापदमस्ति? का विभक्तिः? ल्यप् प्रत्ययः। धारयति, धारयति क्रियापदं परिधारयति। धारयति धारयति क्रियापदं नहीं, धा धातु ल्यप् प्रत्यय, धरति धरति उपसर्ग, धा धातु ल्यप् उपसर्ग। किं क्रियापदं? चिन्तयन्तु, रूपं पश्यन्तु, एवमेव न वदन्तु। धा धातु, धरती का ध। वर्तमान काले रूपं भवति दधाति, धत्तः, दधति, धा धातु अस्ति। धारयति इति धातुः अत्र नास्ति, अर्थः धारयति। अक्षय महोदय पृष्ठतः पश्यतु, केषाञ्चन मैक् अन्म्यूट् भवति। भवान् अस्ति, होस्ट अस्ति वा? कृतवान् अस्मि। समीचीनम्, अस्तु। तो धारयति इति धातुः अस्ति, किन्तु भिन्नः धातुः। धारयति, धारयतः, धारयन्ति। धरति अपि धातुः अस्ति, ण्यन्ते धारयति, अण्यन्तम् अस्ति तर्हि धरति, धरतः, धरन्ति। धातुः सः अस्ति, किन्तु अत्र सः धातुः नास्ति, समानार्थक धातुः अस्ति, अतः कन्फ्यूजन मास्तु। धा धातुः अस्ति, दधाति, धत्तः, दधति। एकवारं वदन्तु, दधाति, धत्तः, दधति, दधाति इति धातुः अस्ति। यथा दा धातुः अस्ति, ददाति, दत्तः, ददति। धा धातुः अस्ति तर्हि दधाति, प्रथमं द अनन्तरं धा, दधाति, धत्तः, दधति। तर्हि सः धा धातुः अस्ति, तस्मात् उपसर्ग अस्ति परिधा, अन्यत् ल्यप्, परिधाय। यदि ध्रुव धातुः अस्ति तर्हि किं भविष्यति? परिधृत्य। परिधृत्य।
हाँ, उपकृत्य, संहृत्य, परिधृत्य और धारयति धातु अस्ति तर्हि किं भविष्यति? परिधारयति अस्ति तर्हि परिधार्य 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 किं भवति? परिधार्य। एतं भेदम् अवगच्छामः। अस्तु, अग्रे अस्ति तौ उभौ अपि ब्राह्मणवेषं परिधार्य युधिष्ठिरस्य राजभवनं सम्प्राप्तवन्तौ। अधुना अर्जुनः न स्मरति यत् श्रीकृष्णः मां किमर्थम् आनीतवान्, केवलम् आहूतवान् अस्ति, प्रतिदिनं गच्छन्ति यथा तथैव अद्य अपि आनीतवान् इति सः चिन्तितवान्। तर्हि तत्र गच्छतः उभौ अपि ब्राह्मणवेषं परिधाय तत्र गच्छतः यदा तौ युधिष्ठिरस्य राजभवनं सम्प्राप्तवन्तौ तदा अग्रे सः जानाति। तर्हि सम्प्राप्तवन्तौ अत्र कः धातुः, कः उपसर्गः, किं कथं रूपम्? प्र अपि अस्ति आ अपि अस्ति। अस्तु, कः कः उपसर्गः एकदा वदन्तु। सम अधिकम आ प्र अधिकं प्र आप अधिकमा धातु। एवं वा? न सम अधिक प्र भवति। आपनोति धातु। एवं आपनोति धातु। आप धातु। आप हाँ, सम अधिकम प्र। सम अधिकं प्र उपसर्ग अस्ति। सम अधिकं प्र, प्र उपसर्ग अस्ति, धातु अस्ति आप, अतः आ इति उपसर्गः नास्ति। अत्र स्क्रीन् अहं दर्शयामि, द्रष्टुं शक्नुवन्ति खलु भवन्तः? आम्। समाह्वयति अत्र समाह्वयत्, सम्प्राप्नोति अत्र सम्प्र आप, सम्प्राप्नोति, सम्प्राप्नोति एतस्य वर्तमानकालस्य रूपम् अस्ति सम्प्राप्नोति। तर्हि भूतकाले किं रूपं भविष्यति? समप्राप्नोत। किं भविष्यति? समप्राप्नोत्। सम्प्राप्नोति, समप्राप्तवत्। समप्राप्नोत्। प्राप्तवतौ। हाँ, समप्राप्नोत्। समप्राप्नोति किं? द्विवचने नहीं, संप्राप्नो द्विवचनं न पृच्छामि, एकवचनं। संप्राप्नोति एतस्य भूतकालं पृच्छामि। समप्राप्नोत् होगा न महोदय? समप्राप्नोत् नैव। समप्राप्नोत् कथं भवति वदतु भवती। सम अधिकं प्र अधिकं सम्प्राप्नोत्। सम्प्राप्नोति होगा। सम्प्राप्नोति होगा। साधारण नियम अस्ति, सम्प्राप्नोति उपसर्ग सहितम् अस्ति। पृष्ठतः पश्यतु, कस्यचित् डिस्टर्बेन्स् अस्ति। अक्षय महोदय, प्रतिध्वनिः आयाति मम। भावना महोदय, भवत्याः मैक् एव डिस्टर्बेन्स् अस्ति, ततः भवती शृणोतु, ततः आवश्यकं तदा अनम्यूट् कृत्वा वदतु, पुनः म्यूट् करोतु। तत्र नेटवर्क समस्या स्यात् कदाचित्। सम्प्राप्नोति ईकारं निष्कासयन्तु, उपसर्ग यत्र अस्ति तत्र ईकारं निष्कासयन्तु। हाँ, सम्प्र, सम्प्र और आप्नोत्, अत्र आ स्थाने इतोपि एकः आ आगच्छति, किन्तु तस्य लाभः नास्ति। सम्प्र आप्नोत्, सम्प्राप्नोत्, आप्नोति एतस्य भूतकाले आप्नोत् एव, आप्नोत् नास्ति, आप्नोत्। सम्प्र आप्नोत्, सम्प्राप्नोत्। समप्राप्नोत् किमर्थं न भवति? उपसर्गाः पश्चात् एव योजयतु। आगच्छति। एवं नियमः नास्ति यत् एक उपसर्गात् अनन्तरम् अकारः आगच्छति। धातु पूर्वम् उपसर्गात् अनन्तरं। धातु पूर्वम् आगच्छति। धातोः पूर्वम् आगच्छति।
और यदि धातु स्वर आदि है उससे पहले आ आता है, आपनोति है तो उससे पहले आ आएगा, आ आपनोत, पर दोनों आ मिलके भी आ बन जाएगा, इसलिए उसकी गणना नहीं होती। ऐ ई अन्यत् अक्षरमस्ति तदा संधि नियमेन भेदः भवति। ऐक्षत ऐहत इति भवति, अत्र भेदः न भवति। स्पष्टम् अधुना? समप्राप्नोत् परीक्षायां पृच्छामि एतं विकल्पं स्मरन्ति खलु अधुना? अस्तु, तौ तत्र सम्प्राप्तवन्तौ एतस्य लङ् लकारे प्रयोगं कृत्वा वदन्तु। तौ उभौ अपि ब्राह्मणवेषं परिधाय युधिष्ठिरस्य राजभवनं सम्प्राप्नुताम्। सम्प्राप्नुताम्, सम्प्राप्नोत्, सम्प्राप्नुताम्। बहुवचने किं भविष्यति? ते सम्प्राप्नुवन्। उभे अपि सम्प्राप्नुवन्। ते अपि सम्प्राप्नुवन्। वन्। हाँ। तौ उभौ अपि महाराजस्य युधिष्ठिरस्य राजभवनं सम्प्राप्तवन्तौ। सम्प्राप्नुतम् अथवा ताम्? सम्प्राप्नुताम्। सम्प्राप्नुताम्। ताम्, प्रथम पुरुष ताम्। महाराजः युधिष्ठिरः तयोः ब्राह्मणयोः सेवां विधाय आगमनस्य कारणम् अपृच्छत, पर्यपृच्छत्। कारणम् अपृच्छत्, परि अपृच्छत्, पर्यपृच्छत्। विधाय अत्र उपसर्ग अस्ति, कः धातुः? विधाय धा धातु इदानीमेव परिधाय कृते। हाँ, यथा परिधाय अस्ति तथैव विधाय। परि उपसर्ग अस्ति तर्हि तस्य अर्थः भवति परिधारयति, पहनता है, धारण करता है, किन्तु विधाय विदधाति, परिदधाति, धारयति। विदधाति इत्युक्ते करता है, विदधाति। वि उपसर्ग अस्ति तो धारण करना अर्थ नहीं है। देखिए, उपसर्गेण धात्वर्थः बलात् अन्यत्र नीयते। कहाँ तो धारयति अर्थ और कहाँ करता है। और विदधाति से बना हुआ एक शब्द आप प्रयोग करते हैं, विधान, विधान सभा प्रयोग करते हैं ना, वहां पर हमारे लिए बहुत सारे विधान बनाए जाते हैं, विधान किए जाते हैं, कानून। तो विधान मतलब करना, विदधाति विधाय। अस्तु, तो महोदय विदधाति इत्युक्ते किम्? करता है, सेवां कृत्वा, सेवां विधाय, सेवां कृत्वा, तयोः सेवां कृत्वा आगमनस्य कारणम् अपृच्छत्। भो देवौ भवन्तौ किमर्थम् आगतवन्तौ? अहं भवतोः कां सेवां कर्तुं शक्नोमि, इतोपि किं कर्तुं शक्नोमि इति आगमनस्य कारणम् अपृच्छत्। विधाय इत्युक्ते कृत्वा, विधाय इत्युक्ते कृत्वा। ब्राह्मणः धर्म, सः अधुना ब्राह्मणः अस्ति। ब्राह्मणः कृष्णः धर्मराजं प्रत्यभाषत। प्रत्यभाषत किं क्रियापदं, कः उपसर्गः? लङ्लकारे कथं रूपाणि? प्रति उपसर्गः, अभाषत, लकारः, भाष धातुः। भाष धातु, प्रत्यभाषत। एतस्य अग्रे प्रयोगः कथं भवन्ति? प्रथम पुरुषे एकवचने, द्विवचने, बहुवचने, रूपाणि कथं? प्रत्यभाषत, प्रत्यभाषेतां, प्रत्यभाषन्त, प्रत्यभाषथाः, प्रत्यभाषेथां, प्रत्यभाषध्व, प्रत्यभाषे, प्रत्यभाषावहि, प्रत्यभाषामहि। समीचीनं, बहु सुन्दरं। प्रत्यभाषे, प्रत्यभाषावहि, प्रत्यभाषामहि। हे राजन्, शुष्क चंदन दारूणां,
शुष्कं जानन्ति यदि वस्त्रमस्ति अत्र जलं भवति जलं स्थापयामि तर्हि आर्द्रम् आतपे स्थापयामि सूर्यप्रकाशे तर्हि शुष्कं वृक्षः यदा जीवितः भवति तदा आर्द्रः भवति वृक्षः किन्तु यदा वृक्षस्य छेदनं कुर्मः आतपे स्थापयामः बहुकालानन्तरं काष्ठं किं भवति शुष्कम् दारु दारु शुष्कं भवति दारु किं भवति शुष्कं भवति शुष्कं भवति किन्तु आम्रदारु न जम्बूवृक्षदारु न चन्दनदारु चन्दनदारूणां कीदृशानां चन्दनदारूणां शुष्कचन्दनदारूणां शुष्कचन्दनदारूणाम् अंशभारं कामये एकं बृहत् भारं तस्य अहं कामये अंशभारं क्विंटल टन इति एवं बृहदाकारं कामये अथवा शरीरस्य तुल्यं भारं तर्हि अंश इति स्कन्धभार इति भवति किन्तु अत्र तावत् नास्ति बहु पर्याप्तमात्रायाम् अहम् अंशभारं कामये कामये इच्छामि अहं बहूनि चन्दनदारूणि इच्छामि यज्ञ होम इत्यादिकं कर्तुम् आवश्यकता अस्ति अधुना एकस्य जनस्य अस्माकं भारः 70-80 किलोमितं भवति तदानीं तेषां भारः भीमः अर्जुनः श्रीकृष्णः तेषां भारः कियान् भवति 200-300 किलोमितं तु भवेत् एव ततोपि अधिकं तर्हि तावद् यदि भारयुक्तं यदि काष्ठम् आवश्यकं तर्हि एकस्य द्वारस्य भारं कियान् भवति 50 किलो अद्यत्वे तु 10 किलो 5 किलो एव भवति तस्मिन् समये द्वाराणि अपि बहु भारयुक्तानि भवन्ति स्म तर्हि तदर्थं बहूनि काष्ठानि आवश्यकानि भवन्ति तर्हि युधिष्ठिरः किं करोति तदा वर्षाकालः प्रावर्तत यदा एतौ ब्राह्मणौ गतवन्तौ तदा उष्णकालः न आसीत् शीतकालः न आसीत् कः कालः प्रावर्तत वर्षाकाल एतस्य कृते एकः हलन्त शब्दः अस्ति स्मरन्ति वा वृष्टिकालः प्रावृष् प्रावृट् प्रावृट् कालः प्रावर्तत प्रावृषि सप्तमी विभक्ति प्रावृषि ते युधिष्ठिरस्य राजद्वारम् अगच्छताम् अस्तु क्षम्यतां प्रावृट् कालः प्रावर्तत अतः युधिष्ठिरः केनचित् प्रकारेण वा दारु आनीयते चेत् आर्द्रं भविष्यति वर्षाकाले यदि वनं गत्वापि काष्ठम् आनयामः तर्हि शुष्कदारु प्राप्तुं शक्यते वा न कुत्रचित् वृक्षं यदि छेदयामः तदापि आर्द्रं भवति कदाचित् कुत्रचित् रक्षितमस्ति ततः आनयामि चेदपि नयन आनयन समये आर्द्रं भवति अतः संभावना एव नास्ति पूर्वतः सूचना भवति तर्हि कर्तुं शक्नुमः अतः कुतश्चित् अपि क्षम्यताम् आनीयते आनयामः चेत् तत् दारु आर्द्रं भविष्यति तथापि युधिष्ठिरः सेवकान् नगरं प्रति प्रेषितवान् अत्र उपसर्गः अस्ति वा प्रेषितवान् उपसर्ग अस्ति वा नास्ति अस्ति प्र उपसर्ग अस्ति इष धातु अस्ति प्रेषयति अत्र द्विविधः धातु अस्ति एकं प्रेषय इति स्वयं धातु अस्ति तत्र उपसर्ग नास्ति यदि प्रेषय इति धातु अस्ति तर्हि तस्य रूपं किं भवति अप्रेषयत् एवमपि रूपं भवति द्वितीयमस्ति प्र इष धातु अस्ति प्र इष प्र ऐषयत् ऐच्छत् इति भवति खलु प्र ऐषत् तर्हि प्रैषयत् इति रूपं भवति द्विविधः अपि धातुः अस्ति अप्रेषयत् अपि साधु प्रैषयत् अपि साधु द्विविधः अपि धातुः अस्ति किन्तु एतस्य कृते अन्य धातूनां कृते तथा नास्ति
अत्र उपसर्ग सहित धातु अस्ति प्रेषितवान् प्रैषयत्। ते सेवकाः सर्वत्र परिभ्रम्य, परिभ्रमित्वा अथवा परिभ्रम्य, परिभ्रम्य भ्रम्य उपसर्ग परिभ्रम्य उपसर्ग योगे ल्यप न कुत्रापि शुष्कचन्दन काष्ठं प्राप्तवन्तः। ते सर्वेपि सेवकाः सर्वत्र परिभ्रान्तवन्तः, भ्रमणं कृतवन्तः, परिभ्रान्तवन्तः, कुत्रापि शुष्कं चन्दनकाष्ठं न प्राप्नुवन्, न प्राप्तवन्तः। ततः धर्मराजः न्यवेदयत्। यदा ते प्रत्यागत्य धर्मराजं न्यवेदयन् यत् कुत्रापि शुष्क चन्दनकाष्ठम् उपलब्धं नास्ति, तर्हि धर्मराजः तौ ब्राह्मणौ न्यवेदयत् इदानीं शुष्कं चन्दनकाष्ठं कुत्रापि नैव मिलति, नैव प्राप्यते। अन्यत् किमपि इच्छतः चेत् कृपया वदताम्, सहसा दास्यामि इति। शुष्कचन्दनकाष्ठं दातुम् अहं समर्थः नास्मि। इतोपि अन्यत् किमपि इच्छतः तर्हि उच्यताम्। तर्हि उच्यताम्। तदा कृष्णः प्रत्यवदत् मास्तु, मास्तु, अन्यत् किमपि मास्तु। शुष्कचन्दनकाष्ठं नास्ति चेत् अन्यत् किमपि वयं न इच्छामः, आवां किमपि न इच्छावः। अहम् अन्यत् किमपि न अभिलषामि। अत्र उपसर्ग अस्ति वा अभिलषामि? अभि इति अस्ति। अभि अभिलषामि, अभि उपसर्ग अस्ति, लश इति धातु अस्ति। अभिलाषा करना, इच्छा करना, इच्छामि, अभिलषामि, वाञ्छामि, पर्यायवाची, कामये पर्यायवाची क्रियापदम्। अक्षय महोदय से प्रश्न अस्ति धा धातोः प्रयोग दा उपसर्गेण सह एव भवति वा? हाँ, दा इति उपसर्गः नास्ति। ददाति अत्र दा, द, दधाति अत्र द इति उपसर्गः नास्ति। एषः क्रियापदानाम् एकः प्रकारः अस्ति, विशेष क्रियापदानि भवन्ति। तत्र क्रियाया एव द्वित्वं भवति। क्रियाया एकम् अक्षरम् अस्ति, तदक्षरं द्विः उच्चारितं भवति। ददाति तर्हि दा द्विवारम् उच्चारितं भवति। दधाति अत्र दधाति एवम् अस्ति, किन्तु व्याकरण नियमेन प्रथमम् अक्षरं लघु भवति। दधाति इति नास्ति, दधाति, दधति, दधासि, दधासि इति प्रयोगः भवति। किन्तु सः उपसर्गः नास्ति, क्रियाया एव प्रथमम् अक्षरं द्विउच्चारितं भवति। तर्हि वयम् अन्यत् किमपि न इच्छामः, न अभिलषामः। अहम् अन्यत् किमपि न अभिलषामि। ततः अर्जुनेन सह श्रीकृष्णः तेन एव ब्राह्मणवेषेण कर्णस्य द्वारं प्राप्तवान्। अत्र उत्तरं सः श्रुतवान्, अर्जुनः अपि श्रुतवान्। तद् उत्तरं प्राप्य अर्जुनेन सह कर्णस्य द्वारं प्राप्तवान्। कर्णः श्रद्धया तौ समसेवत। समसेवत वर्तमान काले किं रूपम्? समसेवत वर्तमान काले किं रूपम्? समसेवते समसेवते समसेवेते समसेवते। समसेवते न संसेवते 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 क्षम्यताम्। उपसर्ग सम अस्ति, सम नास्ति। सम संसेवते सम अनन्तरं से अस्ति, सेवते। तर्हि म अस्ति, आधा म अस्ति, सः अनुस्वारे परिवर्तितः भवति। संसेवते बोला सम जाएगा अथवा सन, जो भी आप बोलते, लेकिन लेखनम अनुस्वारम संसेवते अथवा संसेवते। अत्र यदि गोवा अथवा महाराष्ट्र अनुसारम् उच्चारणं कुर्मः संसेवते औ इति उच्चारणं भवति। अस्तु,
कर्णः तौ श्रद्धया समसेवत सः तौ आसन्दयोः उपावेश्य आगमनस्य अभिप्रायं पर्यपृच्छत्। उपावेश्य इति अस्ति। एतस्य यदि वर्तमानकालं कुर्मः तर्हि किं भविष्यति रूपम्? उपाविशति उपविशति न उपाविशति उपाविशति किं भविष्यति? उपाविशति। अतः उपविशति एतस्य यदि ल्यप् कुर्मः तर्हि उपविश्य इति भवति, उपाविश्य इति न भवति। अत्र भेदः अस्ति द्वयोः शब्दयोः मध्ये। भेदः अस्ति किन्तु बहु द्विप्रकारेण अपि प्रयोगः भवति। उपवेश्य इति साधु, उपवेश्य तेनापि सह एव अर्थः आगच्छति। कदाचित् एवमेव अनभ्यासकारणेन उपावेश्य इति प्रयोगं वयं कुर्मः तर्हि उपवेश्य इति वदामः, कार्यं चलति। उपवेशयति उपवेश्य, उपविशति उपविश्य, ण्यन्तं नास्ति तदा उपविशति अहम् उपविश्य पाठयामि, भवान् उपविश्य पठति। उपविश्य और अत्र अस्ति उपवेश्य तर्हि उपवेशयति। कर्णः तौ उपवेशयति, उनको बिठाता है। उपवेश्य आगमनस्य अभिप्रायं पर्यपृच्छत्। यथा युधिष्ठिरः कृतवान् तथैव एषः अपि समसेवत उपवेश्य आगमनस्य कारणं पर्यपृच्छत्। समानता अस्ति। अग्रे पश्यामः। कृष्णः तदेव वाक्यं शुष्कचन्दनदारूणाम् अंशभारं कामये शरीरस्य भारयुक्तं भारतुल्यम् अहं चन्दनदारूणां चन्दनकाष्ठानां इच्छां करोमि, कामनां करोमि। एतावन्ति चन्दनदारूणि इच्छामि इति। आवर्तयत्, आवर्तयत् इत्युक्ते किम्? आवर्तन करना। हाँ, वर्तमान काले आवर्तयति आवर्तयति आवर्तयति। डर डर के क्यों बोल रहे? आवर्तयति किन्तु अत्र आ किमर्थमस्ति महोदय? आवर्तनमस्ति इति कृतं। आवृत्तिं करोति, पुनरावृत्तिं करोति। एकं वाक्यं युधिष्ठिरम् उक्तवान्, तमेव वाक्यम् अत्र आवर्तितवान्। आवर्तयति लङ् लकारे आवर्तयत्, आवर्तयत् न, अवर्तयत् आवर्तयत्। तदेव वाक्यं पुनः उच्चारितवान्। तत् श्रुत्वा कर्णः सहसा धनुः समुत्थापितवान्। समुत्थापितवान् वर्तमान काले किम्? समुत्थापयति समुत्थापयति। अस्तु, अधुना लङ् लकारे किम्? समुत्थापयत्। लङ् लकारे सम्यक् स्थापितवान्, सम्यक् स्थापति वा? व्याख्यां न पृच्छामि। लङ् लकारे रूपम् समुत्थापयत् होगा ना महोदय? देखते, चलिए एक बार। अत्र उपसर्ग अस्ति वा? सम अधिकम उत्थाप कार्यं न करोति। उत्था कः उपसर्ग अस्ति? सम अधिकम उत् अधिकम स्था धातु सम और स्था धातु। तर्हि इतोपि कोऽपि उपसर्ग अस्ति वा सम स्था मध्ये? उत् महोदय सम् अधिकम् उ अस्ति, ह्रस्व उ उत् अस्ति। उत् क्षम्यताम्, उत्। कः उपसर्ग अस्ति? सम् अधिकम् उत् अधिकं स्था धातु। सम अधिकम उद अधिकम स्था धातु। हाँ, तर्हि अधुना वदन्तु, स्था धातोः लङ् लकारे किं भविष्यति? अस्थापयत्। हाँ, स्था धातु अस्ति वा? आम्, स्था स्था अस्ति तर्हि तिष्ठति भवति। स्थापय।
ण्यन्त धातु अस्ति स्थापय किमस्ति स्थापय अस्तु सम उद और स्थापय लङ् लकारे किं रूपं भविष्यति वदन्तु स्थापयति स्थापयत् स्थापयति स्थापयत् सम उद कुत्र गमिष्यत आमां समुत्स्थापयत् समुत्स्थापयत् समुदस्थापयत् हाँ स्थापयति एतस्य लङ् लकार अस्थापयत् किमर्थं कन्फ्यूजन स्थापयति उपसर्गं पार्श्वे कुर्वन्तु स्थापयति एतस्य लङ् लकारः स्थापयति एतस्य लङ् लकारः अस्थापयत् तत्र अवगमने कुत्रापि क्लेशः अस्ति वा स्थापयति एतस्य लङ् लकारे अस्थापयत् मूलरूपाणि स्मरणीयमस्ति अत्र महोदय सम उद् अतः उपसर्गान् एकवारम् अवगच्छन्तु एक और एक दो होता है इति वयं हस्तेन जानीमः किमर्थं बाल्यकाले अभ्यासं कृतवन्तः वारं वारं प्रयोगं कृतवन्तः गणितवन्तः एकं वातायनं द्वितीयं द्वे वातायने अतः तत् मनसि गणना तस्य भवति किन्तु प्रथमवारं बाल्यकाले एकम् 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 इति गणनां कृतवन्तः शनैः शनैः अत्रापि बहु त्वरा मास्तु किञ्चित् वयं लिखित्वा अभ्यासं करवामः पुस्तके ये अभ्यासाः सन्ति लेखनार्थं सन्ति लेखन समय मनः अपि तत्रैव भवतु अन्यथा किं भवति वयं ज्येष्ठाः भवामः बहूनि कार्याणि एकस्मिन् समये साधयामः तर्हि एकत्र लेखनं चलति अन्यत्र गृहे कदा किं करणीयं व्यवसाये किं करणीयम् इत्यपि चिन्तनं चलति तत् अत्र लेखन समय सर्वं स्थगयित्वा सम उत अस्थापयत् सम उत समुद अस्थापयत् द अर्ध अस्ति अस्थापयत् समुद स्थापयत् यावत् पर्यन्तं प्रैक्टिकल न कुर्मः लिखित्वा न करिष्यामः तर्हि नूतनः विषयः अवगमने कदाचित् क्लेशः भवति नूतनः विषयः भवति किञ्चित् अपरिचितः विषयः भवति तत्रापि किञ्चित् भिन्न भिन्नता भवति तर्हि लेखनेन व्यवहारकुशलता भवति व्यवहारः सम्यक् भवति अतः लिखित्वा उच्चार्य च अभ्यासं कुर्वन्तु भविष्यति असम्भवं नास्ति कठिनं नास्ति किन्तु अवधानम् अधिकम् आवश्यकं कर्तुम् अर्हन्ति सर्वे कर्तुं शक्नुवन्ति करणीयम् एव अस्ति मुक्तिः नास्ति ऋते ज्ञानात् नास्ति मुक्तिः ऋते ज्ञानात् न हि मुक्तिः न मुक्तिः ज्ञानम् आवश्यकम् अद्य नो चेत् अग्रे किमर्थम् अग्रे अतः बलेन मास्तु अहं वदामि करणीयम् एव अस्ति अतः मास्तु स्वेच्छया यथा भवन्तः अद्य पर्यन्तं कृतवन्तः तथैव अत्र किञ्चित् इतोपि अवधानं कृत्वा कुर्वन्तु समुदस्थापयत् त हलन्तः सम्यक् लिखितवती अश्विनी महोदय समुदस्थापयत् त हलन्त लङ् लकारे अस्ति परस्मैपदी अस्ति अस्तु सर द का त हो जाएगा हाँ समुदस्थापयत् उत उपसर्ग अस्ति लङ् लकारे द एव भवति अस्तु अग्रे चलामः त्वरितमेव सः किं कृतवान् कर्णः तत् वचनं श्रुत्वा सहसैव धनुः समुदस्थापयत् स्वयं उत्थितवान् स्वयं समुदतिष्ठत् कर्णः समुदतिष्ठत् कर्णः समुत्थाय धनुः समुदस्थापयत् त्वरितमेव बाणैः द्वाराणि आसन्दान् कपाटान् किं कृतवान् पर्यङ्कान् इत्यादीन् बहूनि चन्दनदारु निर्मितानि वस्तूनि विखण्डितवान् विखण्डितवान् एतस्य वर्तमानकाले किं रूपम् विखण्डति
विखण्डयति हाँ विखण्डयति विखण्डयति अस्तु विखण्डयति एतस्य लङ्लकारे किं रूपम् व्यखण्डयत् व्यखण्डत् व्यखण्डयत् खण्डयत अखण्डयत् य भवति अक्षय महोदयस्य श्वेता महोदयस्य दल बदली चलति वा एष वर्तमान काले विखण्डति वदति भूतकाले व्यखण्डयत् करोति श्वेता महोदय विखण्डयति वदति व्यखण्डत् करोति एवमस्ति वा दल बदल व्यखण्डयत् व्यखण्डयत् वि अखण्डयत् व्यखण्डयत् एवं तयोः पुरतः चन्दनकाष्ठानां राशिं कृतवान् राशिम् इत्युक्ते संग्रहम् ढेर लगाना इकट्ठा करके जो ढेर लगाते उसको बोलते हैं राशि खेत में से गेहूं काट के लाते हैं अनाज निकाल के और घर में ला करके ढेर इकट्ठा जो करते हैं उसको ढेर बोलते हैं हिंदी भाषा में और संस्कृते वदामः राशि राशि शब्द धनराशि विषय अपि अस्ति सः अपि धन का ढगला ढेर तस्य कृते राशिं कृतं तद् विलोक्य कृष्णः कर्णम् अपृच्छत् भो राजन् भवान् किमर्थम् एतानि बहुमूल्यानि द्रव्याणि विनाशयति विलोक्य तद् विलोक्य तद् इति शब्द वस्तुतः दृश्य विषय तद् दृश्यं विलोक्य नो चेत् तं राशिं विलोक्य श्रीकृष्णः कर्णम् अपृच्छत् भो राजन् विलोक्य उपसर्गं स्मरतु भो राजन् भवान् किमर्थम् एतानि बहुमूल्यानि वस्तूनि विदारयति विनाशयति विखण्डयति सः पश्यति कृष्णः सर्वं सः द्वाराणि विखण्डितवान् किन्तु तदा न वदति विखण्डनानन्तरं वदति किमर्थं विखण्डयति इति तदा कर्णः प्रत्यवदत् हे विप्रवर सम्प्रति वर्षाकालः चलति एकः विदारयति वदति सम्प्रति प्रावृट्कालः एकः न प्राप्तम् इति कृत्वा वदति प्रावृट्कालः उत्तरं द्वयोः अपि प्रावृट्कालः कुत्रापि शुष्कं काष्ठं न समुपलभ्यते उपरितनानि वाक्यानि विलोक्य अत्र एतस्य वर्तमानकाले किं रूपम् विलोक्य वर्तमानकाले किं रूपम् विलोकते विलोकते अस्तु लङ्लकारे किं रूपम् अधुना संस्कृते यानं पटरी उपरि आगच्छति व्यलोकत समीचीनं विलोकते व्यलोकत विनाशयति लङ्लकारे किं रूपम् व्यनाशयत् अविनाशयत् तो नहीं करेंगे ना न अस्तु विनाशयति एतस्य ल्यप प्रत्यये किं रूपम् विनश्य अथवा विनाशयति विनाश्य विनाश्य ण्यन्तो में पाठयति संपाठयति किं भविष्यति संपाठ्य संपादयति किं भविष्यति संपाद्य तो जो यह है पाठयति प्रापयति ण्यंत का जो यह है उस यह से पहले वाले अक्षर को हलंत कर देना ण्यंत बन जाएगा ण्यंत का ल्यप अंत का टी हटा दीजिए पाठयति पाठयित्वा संपाठयति संपाठ्य अस्तु कर्णः प्रत्यवदत् सम्प्रति वर्षाकालः प्रावृट्कालः प्रचलति एतयोः अहं न पृच्छामि कुत्रापि शुष्कं काष्ठं न समुपलभ्यते समुपलभ्यते एतस्य लङ्लकारम् समुपलभ्यते लङ्लकारः कः उपसर्गः किं क्रियापदम्
समुपालभ्यत समुपालभ्यत हाँ, समुपालभ्यत। उपसर्गः कः अस्ति? सम अधिकम सम अधिकम उप नास्ति पूर्णमस्ति अतः समुपा भवति प्रायः। सम उपलभ्यते, लभ्यते एतस्य लङ् लकार अलभ्यत, लभ्यते एतस्य लङ् लकार अलभ्यत। अब उप इति हलन्त अस्ति वा? नास्ति। नास्ति। एतत् अवधानं। तर्हि सम अधिकम उ मिलित्वा समुपा, समुप, समुप। किन्तु अलभ्यत, समुप अलभ्यत, समुपा लभ्यत, समुपा लभ्यत। समुपा लभ्यत वस्तुतः लभ धातोः प्रयोगः लभते, लभेते, लभन्ते, किन्तु अत्र लभ्यते इति प्रयोगः अस्ति कर्मवाच्ये अस्ति। वयं व्यवहारे समयं न लभ्यते इति वदामः, तर्हि समय नहीं मिला, मैं समय को प्राप्त नहीं कर पा रहा हूं, इसलिए समयं न, अहम भोजनम न लभ्ये, न अहम भोजनम न लभे, अहम धनम लभे, अहम लभे, मया धनम न लभ्यते, मया भोजनम अधिकम लभ्यते। कर्मवाच्ये यदा यह सर्वत्र न आगच्छति। अवधानार्थम् उक्तवान् अस्मि, बहु गंभीरतायां मास्तु, अग्रे यदा वयं कर्मवाच्यं पठामः तदा अवगमनं भविष्यति। यत्र कुत्रापि मिलिष्यति चेत् तदानयने पुनः आर्द्रं भविष्यति। मिलिष्यति इति लृट् लकारे मेलिष्यति इति भवति। मिलिष्यति, लिखति, लेखिष्यति, मिलति, मेलिष्यति। यत्र कुत्रापि मेलिष्यति चेत् तदानयने पुनः आर्द्रं भविष्यति। वर्षाकाले कुत्रापि लाभः सम्भवः नास्ति, किन्तु कदाचित् मिलति चेदपि आनयने नयनेपि आर्द्रं भविष्यति। भवान् केवलं शुष्कं काष्ठम् अभिलषति, अतः उपायान्तराभावात्, उपायान्तराभावात् अत्र शब्दद्वयमस्ति, उपाय अन्तर, उपाय अन्तर। अन्तर इत्युक्ते किम्? दूसरा। उपाय अंतर, अंतर इत्युक्ते दूसरा, उपायांतर दूसरा उपाय। एकः मार्गः कार्यं न करोति तदा वयं प्लान् बी कार्यं कुर्मः खलु। प्रथमः प्लान्, प्रथमा योजना कार्यं न करोति तर्हि प्लान् बी भवति। उपायान्तरम् इत्युक्ते प्लान् बी। द्वितीय उपाय अन्य उपायस्य अभावात् अथ अभावेन, उपायान्तराभावात् एतानि वस्तूनि विखण्डितवान्। वृष्टिकालः अस्ति, आनेतुं सम्भवं नास्ति, आनयति चेदपि आर्द्रं भवति, तावत् कष्टं कुर्मः, तस्मात् सम्यक् अस्ति एतानि द्वाराणि विखण्डयामि। किञ्च एतानि द्रव्याणि पुनः कालेन निर्मितानि भविष्यन्ति। अहं राजा अस्मि, मम समीपे पर्याप्तं धनम् अस्ति, एतानि द्वाराणि पुनः निर्मातुं शक्नोमि, किमपि कष्टं नास्ति। एतेषां विनाशेन मयि खेदः नास्ति। एतेषां विनाशः भवति तर्हि मम कृते खेदः नास्ति, दुःखं नास्ति। परन्तु इतः अतिथिः यदि रिक्तहस्तेन निवर्तिष्यते, निवर्तते वर्तमान काल, निवर्तिष्यते भविष्यकाल, यदि लङ् लकारे कुर्मः तर्हि कथं रूपं भवेत्? न्यवर्तत, न्यवर्तत, वर्तत, न्यवर्तत, न्यवर्तत। हाँ, न्यवर्तत, थोड़े थोड़े संस्कार बन रहे हैं। न्यवर्तत से न्यवर्तत तक ट्रांसफर हो रहा है, इतोपि अभ्यासं न्यवर्तत। यदि अहं चिन्तयामि मम गृहात् अतिथिः रिक्तहस्तः न्यवर्ततः प्रतिगतवान् इति, तर्हि मयि महान् खेदः भविष्यति, महत् दुःखं, महत् कष्टं भविष्यति इति। परन्तु इतः अतिथिः रिक्तहस्तः निवर्तिष्यते चेत् एतस्य कष्टं मम हृदं भृशं परिपीडयिष्यति, परिपीडयिष्यति लङ् लकारे पर्यपीडयत्, पीडयत्, पर्यपीडयत्, यत् अपीडयत्,
परस्मैपदी सत्यं परि अपीडयत् पर्यपीडयत् परिपीडयति परिपीडयिष्यति परिपीडयतु पर्यपीडयत् एवं उक्त्वा कर्णः सेवकान् आहूय ब्राह्मणेन सह काष्ठभारं प्रेषितवान्। आहूय आहूय अत्र कः धातुः वर्तमानकाले किं रूपम्? आह्वयति। धातु आह्वयति वै धातु। अस्तु आह्वयति एतस्य लङ्लकारे किं रूपम्? अस्तु आगच्छति एतस्य लङ्लकारे किं रूपम्? आह्वयति। यत यत आह्वयत आगच्छति आगच्छति एतस्य आगच्छति आनयति एतस्य लङ्लकारे आनयत्। नयत् आनयत् आनयत् अथवा आनयत आनयत्। अस्तु आरोहति एतस्य लङ्लकारे किं रूपम्? आरोहत आरोहत्। तर्हि आह्वयति एतस्य लङ्लकारे किम्? आह्वयत्। हाँ, अभी भी थोड़ा थोड़ा कहीं कहीं पर गोलमाल हो रहा है, खिचड़ी खिचड़ी। परस्मैपद आत्मनेपद, कोई बात नहीं, खिचड़ी स्वादिष्ट होती है किंतु हर समय नहीं। अस्तु आहूय ब्राह्मणेन सह काष्ठभारं प्रेषितवान्। ब्राह्मण रूपः भगवान् अपि यशस्वी भव इति कर्णाय आशीषं प्रदाय कर्णाय आशीषं प्रदत्तवान्। आशीषं भवतः किम्? किमपि आगतमस्ति अत्र। तद् मध्ये मध्ये न जाने किम् आगच्छति, नेट् चलति तर्हि किमपि चलति, कुत्रापि गच्छति। कट् कृतवान् अस्मि किन्तु तत्र विलम्बेन दर्शयति स्क्रीन् कदाचित्। इतः निष्कासितवान् अस्मि अहं, गतमस्ति सर्वम्। यशस्वी भव इति कर्णाय आशीषं प्रदाय अर्जुनेन सह निरगच्छत्। निरगच्छत् अत्र कः धातुः वर्तमानकाले किं रूपम्? निर्गच्छति। हाँ, उपसर्गः कः? कम धातु निर उपसर्ग। नि उपसर्ग अस्ति, न्यगच्छत् अस्ति, न नि नास्ति, निर्। अस्तु प्रत्यागमनानन्तरं कृष्णः अर्जुनं प्रबोधितवान्। प्रत्यागमन अधुना तौ गृहं प्रत्यागच्छतः। गृहं प्रत्यागच्छतः लङ्लकारे किं भविष्यति? प्रत्यागच्छतः लङ्लकारे किं भविष्यति? प्रत्यागच्छत् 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 प्रत्यागच्छतः प्रत्यागच्छताम् प्रत्यगच्छताम् प्रत्यागच्छताम् हाँ, प्राप्तिः वदति प्रत्यागच्छतां। प्रति आ उपसर्गद्वयं प्रत्या और अगच्छत आगच्छतः इति स्थाने उपसर्ग अस्ति आगच्छतः लङ्लकारे आगच्छतां प्रति आगच्छतां प्रत्यागच्छतां। श्रीकृष्णः प्रत्यागच्छत् श्रीकृष्णः अर्जुनः च प्रत्यागच्छतां श्रीकृष्णः अर्जुनः भीमः च प्रत्यागच्छन्। प्रत्यागत्य अर्जुनं प्रबोधितवान्। प्रबोधितवान् लङ्लकारे प्रबोधितवान् प्रबोधयत् प्राबोधयत् प्राबोधयत् प्र अधिकम् अबोधयत् अबोधयत् प्र अधिकम् अप्राबोधयत् प्र अधिकम् अबोधयत् प्र अधिकम् अबोधयत् प्राबोधयत्।
सखे अर्जुन धर्मराजस्य युधिष्ठिरस्य भवने अपि द्वाराणि आसन्दाः अन्यानि च सर्वाणि द्रव्याणि चन्दनदारुभिः निर्मितानि सन्ति। यथा कर्णस्य द्वाराणि सन्ति तथैव युधिष्ठिरस्य कर्णस्य आसन्दाः सन्ति, तथैव कृष्णस्य युधिष्ठिरस्य अपि आसन्दाः अन्यानि द्रव्याणि अपि सन्ति। परन्तु तानि वस्तूनि प्रदातुं युधिष्ठिरस्य स्मरणं न अभवत्। ओ वृष्टिः अस्ति, बहिः काष्ठं नास्ति, सत्यं, किन्तु अत्र मम गृहे अपि एतानि द्वाराणि, वातायनानि, आसन्दाः, अन्यानि कपाटादीनि वस्तूनि अपि सन्ति, ततः अहं दातुं शक्नोमि इति स्मरणं न अभवत्। तस्य प्रवृत्तिः सहयोगस्य अस्ति, किन्तु दातुं दानस्य या उदारता भवति, या प्रवृत्तिः भवति, तादृशी नास्ति यथा कर्णस्य अस्ति। कर्णः निद्रायाम् अपि जागृतः भवति, तर्हि दाने प्रवृत्तः भवति। युधिष्ठिरः अस्ति तर्हि सम्यक्, नास्ति तर्हि भिन्नम्। किंच शुष्कचन्दनकाष्ठस्य याचने प्रत्युत्पन्नमतिः। भिन्न सः कर्णः प्रत्युत्पन्नमति, तत्कालं तस्य चिन्तने आगतम्, ओ तत्र काष्ठं नास्ति तर्हि कुत्र अस्ति इति उपायान्तरमपि सः जानाति। प्रत्युत्पन्नमति इत्युक्ते यथा प्रसङ्गः आगच्छति तत्कालं बुद्धिः कार्यं करोति, स्फुरति, क्विक रिस्पांस। प्रत्युत्पन्नमतिः उदारमनाः च। उदारमनाः प्रातिपदिकमस्ति उदारमनस्, उदारमनाः, उदारमनसौ, उदारमनसः। उदारमनाः कर्णः तानि सर्वाणि महार्घ वस्तूनि। एषः शब्दस्य महार्घ, कोंकणी भाषा में महाग इति वदन्ति, हिंदी भाषा में महंगा, गुजराती में तो महारग, तो महारग महंगा, मोंघा, गुजराती में मोंघा इति वदन्ति। तो महार्घ वस्तूनि विनाश्य आवाभ्यां समर्पितवान्। याचना समाना अस्ति, ऋतुः समानः अस्ति, अवसरः समानः, किन्तु एकस्य मतिः कार्यं न करोति। एकस्य एक क्षम्यताम्। एकस्य मतिः कार्यं न करोति, अन्यस्य मतिः तत्कालं कार्यं करोति। ध्वनिः आगच्छति खलु मम? आम् आम् महोदय, सम्यक् अस्ति। अस्तु, सम्यक्। वस्तुतः युधिष्ठिरः अपि धर्मं करोति, किन्तु सः विचार्य धर्मे प्रवर्तते। विचारं कृत्वा करणीयम् अस्ति अतः करोमि, अधुना करणीयमस्ति अतः करोमि, सः स्वभावतः प्रवर्तते न, विचारपूर्वकं। यदा इच्छति तदा करोति, यदा मनः भवति तदा करोति। किन्तु कर्णः तु स्वभावतः एव उदारः, तस्य स्वभावे एव उदारता अस्ति। अतः कर्णस्य उदारता महितले, भूतले, धरातले महीयते, महत्वं प्राप्नोति, महिमानं प्राप्नोति। महिमा शब्द महिमन इति नकारांत अस्ति। हम हिंदी भाषायां शृणुमः वयं महिमा चौधरी, महिमा इति आकारांत नाम। वस्तुतः महिमा आकारान्तं नाम नास्ति, महिमन शब्दस्य नकारान्त। महिमा, महिमानौ, महिमानः। यथा वयं दृष्टवन्तः पीवा, भगवान्, भगवत् शब्द नकारान्त, तकारान्त अस्ति, तथैव एषः शब्दः। अथवा आत्मा इति वत्, आत्मा, आत्मानौ, आत्मनः। आत्मन एवमेव महिमन शब्द, महिमा, महिमान, महिमा। महीयते, महिमा युक्तं भवति। एवं प्रकारेण एषः कर्णस्य उदारता पाठः अत्र सम्पन्नः भवति। अहं प्रश्नदृष्ट्या न पृष्टवान् अस्मि अत्र, केवलं प्रारम्भे नपुंसकलिंग महोदय, न पुल्लिंग शब्द, पुल्लिंग शब्द। तर्हि अहं प्रश्नोत्तराणि केवलं प्रारम्भे द्वित्राणि कृतवान्, यतोहि उपसर्गाणां बोधः कारणीय इति एतस्मिन् समये अनिवार्यमासीत्। अतः अन्यविधान् प्रश्नान् न समुत्थापितवान्, पाठमपि पाठदृष्ट्या न पाठितवान् अस्मि, उपसर्गाणां बोधदृष्ट्या, लकारदृष्ट्या किञ्चित् विस्तारं कृतवान् अस्मि। मम आशा अस्ति यत् भवतां कृते एषः पाठः एवं प्रकारेण उपयोगी अस्ति, किन्तु इतोपि किञ्चित् श्रमः आवश्यकः। अतः मध्ये श्वः भवन्तः एतस्य विषये सम्यक् श्रमं कुर्वन्तु।
एतस्य पाठस्य अभ्यासान् विशेषरूपेण एकवारं पुनरावर्तयन्तु। अत्र इतोपि किञ्चित् श्रमः अपेक्षितः। त्यागः एको गुणः श्लाघ्यः किमन्यै गुणराशिभिः इति सुभाषितान्तम् अस्ति। एकः गुणः अस्ति त्यागः, एकः त्यागः इति गुणः श्लाघ्यः अस्ति। श्लाघा शब्द अस्ति प्रशंसा इत्यस्य पर्यायवाची। श्लाघ्यः इत्युक्ते प्रशंस्यः, प्रशंसायोग्यः, श्लाघायोग्यः। सर्वे गुणाः श्लाघायोग्याः, किन्तु तत्र सर्वाधिकं श्लाघायोग्यः श्लाघ्यः गुणः अस्ति त्यागः। यदि त्यागः अस्ति तर्हि सर्वे अपि गुणाः उत्तमाः गुणाः। किम् अन्यै गुणराशिभिः, अन्यै गुणराशिभिः अन्येषां गुणानां राशिः अपि भवति तर्हि को लाभः? त्यागः एकः एव गुणः पर्याप्तः अस्ति सम्पूर्ण गुणराशेः कृते। सम्यक् अस्ति। अत्र पाठं सम्पन्नं करोमि। पाठस्य आधारेण प्रश्नाः सन्ति। एकदा भगवान् श्रीकृष्णः पाण्डवान् प्रत्यागच्छत्। भवान् भ्रातुः समक्षं कर्णं बहु प्रशंसति। ततः एकदा कृष्णः अर्जुनं समाहूतवान्। युधिष्ठिरः सेवकान् नगरं प्रेषितवान्। अस्तु, अत्र पश्यन्तु अभ्यासवाक्यानि सन्ति। अभ्यासे आगतानि क्रियापदानि अत्र सन्ति। आत्मनेपदे अथवा परस्मैपदे इति भवन्तः अत्र विश्लेषणं कुर्वन्तु। प्रत्यभाषत आत्मनेपदे अस्ति, अन्यानि परस्मैपदे एव। प्रत्यवदत्, समाहूतवान्। अत्र उपसर्गस्य भेदं कृत्वा कः उपसर्गः, अवशिष्टं क्रियारूपं किं, प्रत्ययान्तरूपमपि अस्ति समाहूतवान्, अन्यानि सन्ति। तर्हि एतानि भवन्तः अत्र परिशीलयन्तु अभ्यासेन। रिक्तस्थानं पूरयन्तु। प्रति अधिकम् अगच्छत्, अत्र संश्लेषणम् आवश्यकम्, अत्र विच्छेदः आवश्यकः। तर्हि संश्लेषण तथा विश्लेषण प्रक्रिया द्वारा उपसर्गाणाम् अभ्यासस्य प्रश्नद्वयम् अस्ति। प्रति अगच्छत् किं भविष्यति रूपम्? प्रत्यागच्छत्। ध्यान से बोलिए। प्रति अगच्छत्। क्या होगा? प्रत्यगच्छत्। हाँ, यदि ऐसा होगा तो फिर क्या करेगा कंप्यूटर? प्रति आगच्छति भिन्नं क्रियापदं, प्रति गच्छति भिन्नं क्रियापदं। गच्छति एतस्य अगच्छत्, प्रति अगच्छत् प्रत्यगच्छत्। आगच्छति एतस्य आगच्छत्, प्रति आगच्छत् प्रत्यागच्छत्। एतत् अवधानम् आवश्यकम्। अतः एव अभ्यासः लिखित्वा वयं जानीमः सत्यं किं, सम्यक् किं, किन्तु अनभ्यासवशात् आगच्छति अस्ति अथवा गच्छति इति अवधानं न कुर्मः, तत्र दोषः भवति। सावधानी हटी और वाक्य दोहराया। अस्तु, निरगच्छत्। निरगच्छत् समीचीनम्। अग्रे अस्ति सम असेवत। समसेवत। परि अपृच्छत्। एक दो जगह सावधानी की जरूरत है, उनको अच्छे से कीजिए। उपरितनम् अपि अभ्यासं कारयामि, एकदा परिशीलयामि कथं कुर्वन्ति। प्रशंसति, अत्र कः उपसर्ग किं क्रियापदम्? प्रशंसति। प्रशंसति। अधिकम शंसति। हाँ, केवल इतना ही करना है आपको, लंग लकार नहीं पूछा है। प्र उपसर्ग शंसति क्रियापदम।
अस्तु अग्रे विनाशयति अधिकं नाशयति वि अधिकं नाशयति न्यवेदयत् न्यवेदयत् नि अधिकम् अवेदयत् नि अधिकम् अवेदयत् नि अधिकम् अवेदयत् अस्तु अभिलषति अभि अधिकं लशति अभि अधिकं लसति अभि अधिकं लसति सम्यक् प्रत्यवदत् प्रति अधिकम् अवदत् वदत् प्रत्यवदत् अस्तु कर्तुं शक्नुवन्ति न आम्। पर्यपृच्छत् परि अधिकम् अपृच्छ अधिकम् अपृच्छत् परि अधिकम् अपृच्छत् समीचीनम् अस्तु तर्हि अत्रैव वयं पाठं स्थगयामः अन्य कोऽपि प्रश्नः अस्ति तर्हि प्रष्टुं शक्नुवन्ति अन्यथा वर्गं सम्पन्नं कुर्मः अस्ति वा अन्यः कोऽपि प्रश्नः असामञ्जस्यं कुत्रापि प्रश्नपत्रः एकम् अन्य प्रश्नपत्रः द्वितीयम् अन्तरे किम् अन्तरं भवति काका प्रथम कौन से प्रश्नपत्र विषय पूछेंगे वो प्रथम प्रश्नपत्रे प्रथम सिलेबस किम् अस्ति प्रथम प्रश्नपत्रे द्वितीय प्रश्नपत्रे प्रथम प्रश्नपत्रे व्यवहार प्रदीपः पुस्तकस्य प्रथमः स्तबकः द्वितीयः स्तबकः इति विषयाः सन्ति इत्युक्ते प्रथम प्रश्नपत्रे अजन्त हलन्त शब्दानां परिचयः अजन्त हलन्त शब्दानां प्रथमा विभक्तिः तस्य आधारितानि सुभाषितानि द्वितीय स्तबके अस्ति द्वितीयातः सप्तमी तथा संबोधन विभक्ति एतेषां पाठाः पाठस्य आधारेण प्रश्नः सुभाषितानाम् आधारेण प्रश्नः पंचतन्त्रस्य कथा अपि अस्ति कथायाः आधारेण प्रश्नाः भवन्ति तर्हि प्रथम स्तरे व्याकरण अंशाः भवन्ति यथा वयम् उपस्थापनवाक्यानि पश्यामः हिमालयः श्रेष्ठः गिरिः हिमालयः श्रेष्ठः रिक्तस्थानम् कालिदासः प्रसिद्धः रिक्तस्थानम् अथवा तादृशम् अथवा कालिदासः कः इत्यादि विधाः प्रश्नाः भवन्ति अजन्त शब्दानां हलन्त शब्दानाम् आधारेण तत्र सप्तपाठाः सन्ति षट् पाठ्यबिन्दूनां षट् पाठाः अन्ते तस्मै पाणिनये नमः इति पंचतन्त्रस्य कथामुखस्य आधारेण अपि द्वित्राः प्रश्नाः सम्भवन्ति किं नाम नगरी आसीत् तत्र कः राजा आसीत् तस्य के पुत्राः आसन् इत्यादि त्रयाणां पुत्राणां नामानि अथवा एकस्य पुत्रस्य नाम द्वितीय स्तबके पंचतन्त्रस्य अग्रिमा कथा सुभाषितानि सन्ति तत्र पाठ्यबिन्दु विषये प्रश्नाः सम्भवन्ति अन्यत् पाठाः सन्ति एतासां विभक्तीनां तेषां विषये द्वितीय प्रश्नपत्रे तृतीय स्तबकः चतुर्थ स्तबकस्य षट् पाठाः अत्र पर्यन्तं पाठ्यबिन्दु अस्ति तृतीय स्तबके सर्वनाम शब्दाः अव्यय शब्दाः तथा सप्तानामपि विभक्तीनां रूपाणि सर्वनाम शब्दानां तथा प्रथम द्वितीय स्तबकस्य ये शब्दाः सन्ति तेषां सप्तानामपि विभक्तीनां पाठाः तृतीय स्तबके चतुर्थ स्तबके आत्मनेपदीनां धातूनां लट् लकारः लोट् लकारः लृट् लकारः लङ् लकारः पुनः चतुर्णामपि लकाराणां प्रयोगः पंचमः पाठः षष्ठे पाठे उपसर्गः उपसर्गेषु परस्मैपदीनि क्रियापदानि अपि सन्ति आत्मनेपदीनि अपि सन्ति उपसर्गेषु लङ् लकारः अपि अस्ति उपसर्गेषु स्वल्पमात्रायां ल्यप् प्रत्ययः अपि अस्ति अतः एतयोः विषये अपि प्रश्नाः सम्भवन्ति स्पष्टम् सर्वेषां प्रथम प्रश्नपत्रे प्रथम तथा द्वितीय स्तबकौ स्तः सत्यम् इति चिन्तयामि
आम सत्यं तदेव। धन्यवाद महोदय। स्वागतम्। महोदय, हाँ अत्र अन्यः एकः पाठः अपि अस्ति अपरीक्षितकारकं। तर्हि प्रयोगपाठः इत्युक्ते कर्णस्य उदारता इति प्रयोगपाठः। हाँ, प्रयोगपाठ इत्युक्ते कर्णस्य उदारता तथा अपरीक्षितकारकम् इति पञ्चतन्त्रस्य पञ्चतन्त्राणि सन्ति, तत्रत्यम् एकं कारकम् एकं तन्त्रमस्ति। कथा अस्ति सा, अपरीक्षितकारकम् इति कथा अस्ति। धन्यवादः। स्वागतम्। पाठः प्रयोगपाठः एषः। अस्तु, अन्यः कोऽपि प्रश्नः पाठविषये? अस्तु, तर्हि शान्तिमन्त्रेण वयं सम्पन्नं कुर्मः। सुभाषित के ऊपर कैसे क्वेश्चंस आएंगे? सुभाषित में कुछ पंक्ति दी जा सकती है, क्रम विच्छेद करके, क्रम भंग करके उसको क्रमशः लगाना, ये हो सकता है। अथवा 3 चरण दिए हैं और चौथा चरण कौन सा है, 4 अलग अलग सुभाषितों के चरण दिए जाएंगे। जैसे सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः, एक स्थान रिक्त छोड़ दिया, और माँ कश्चित दुख भाग भवेत्। अब ये बीच वाला जो चरण है उसके विकल्प में 4 अलग अलग सुभाषितों के चरण दिए जा सकते हैं, तो वहां सही चरण कौन सा आपको टिक करना रहेगा। तो इस तरह के प्रश्न संभव है। अथवा एतस्मिन् सुभाषिते, एमसीक्यू टाइप ही रहेगा। तो आपको नाम आपका देवनागरी में लिखना आना चाहिए, नाम देवनागरी में लिखना, अंग्रेजी में लिखना, अनुक्रमांक, एनरोलमेंट नंबर, और आपका सेंटर कोड यदि पूछा जाता तो वो भी, ये चीजें आपको ध्यानपूर्वक लिखनी रहेगी। और सुभाषितेषु पाठ्यबिंदु प्रश्नाः संभवन्ति। अत्र किं क्रियापदम् अस्ति, अथवा का विभक्ति अस्ति, अथवा चतुर्थी अधिकानि पदानि कस्याः विभक्त्याः सन्ति, अथवा चतुर्थी विभक्त्याः किं किं पदं, पंचमी अथवा षष्ठी विभक्त्याः किं किं पदं, कति पदानि संख्यारूपेण अपि प्रष्टुं शक्नुवन्ति। तेषां बोधः आवश्यकः। विष्णवे जिष्णवे इति सुभाषितम् अस्ति, तर्हि अत्र मुख्यरूपेण का विभक्ति अस्ति सुभाषिते? चतुर्थी। एवं विभक्तीनां बोधः। राजतः सलिलादग्नेः, राजतः सलिलादग्नेः, अत्र का विभक्ति अस्ति? सम्पन्न पंचमी। तर्हि एवं विभक्तीनां बोधः भवति। अस्तु, तर्हि सम्पन्नं कुर्मः। महोदय, अवशिष्टानि सुभाषितानि भवान् पाठयितुं शक्नोति? पदानि ते सन्ति अत्र। शनिवासरे वर्गं चिन्तयामि, श्वः परश्वः प्रमाणपत्रयोः भवति, शनिवासरे कुर्मः। प्रातः शक्यते वा भवतां कृते समयस्य अनुकूलता सर्वेषां? परश्वः प्रातः। मम कृते नास्ति परश्वः। तदेव, अतः न चेत् प्रातः यदि शक्यते तर्हि करोमि प्रातः। अस्तु, एकवारं शान्तिमन्त्रं कुर्मः। कः वदति शान्तिमन्त्रम्? अहं वदामि महोदय। श्वेता महोदय, स्वागतम्। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। सर्वेभ्यो नमो नमः। नमो नमः। नमो नमः। शुभरात्रि। सर्वेभ्यो नमो नमः। धन्यवाद सर। स्वागतम्। नमो नमः।